यन्त्रोद्धारक हणुमस्तोत्रम् नमामि दूथं रामस्य सुगदं च सुरद्रुमं पीणवृत्तमहाबाहुं सर्वशत्रुनिवारणं नाणारत्नसमायुक्तं कुण्डलादिविराजितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्तगिरौ सदा तुङ्गाम्बोदितरङ्गस्य वाथेण परिशोभिते नाणादेशगदैः सद्भिः सेव्यमाणम् नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चकाद्यैश्च शक्तितः भजामि श्रीहनूमन्थम् हेमकान्तिसमप्रभम् व्यासतीर्थयदीन्द्रेण पूजितं प्रणिदानतः त्रिवारम् यः पटेन्नित्यम् स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितम् लभदे वीष्टम् सन्मासाप्यन्तरे खलु पुत्रार्थी लभदे पुत्रान् यशोर्थी लभते यशः विद्यार्थी लभे विद्यां धनार्थी लभे धनं सर्वता सन्देहो हरिशाक्षी जगत्पतिः यः करोत्यत्र सयाति नरकम् ध्रुवम्